यद्रच्छा यद्रच्छा लाभ लाभ संतुष्टः संतुष्टः द्वंद्व द्वंद्व अतीतः अतीतः विमत्सरः विमत्सरः समाहा समाहा सिद्धाव सिद्धाव असिद्धाव च चा ಿ ಅಪಿಬ್ಯೆ ನಿಬ್ಯೆ ಯದೃಚ್ಛಾಂತುಷ್ಟೋ ಯದೃಚ್ಛಾಷ್ಟೋ ್ವಾತಿ ವಿಮತ್ಸರ ದ್ವಂದ್ವತೀ ವಿಮತ್ಸರ समः च समसिद्धावसिद्धौ च कृत्वापि न निबध्यते कृत्वापि न निबध्यते यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः सिद्धावसिद्धौ च कृत्वापि न निबध्यते समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धव सिद्धौ च कृत्वापि न निबद्धयते कंटेंट विद व्हाटएवर गेन कम्स ऑफ इट्स ओन अकॉर्ड एंड फ्री फ्रॉम एनवी दे आर बियॉन्ड द डुअलिटीज ऑफ लाइफ बीइंग इक्विपॉइज्ड इन सक्सेस एंड फेलियर दे आर नॉट बाउंड बाय देयर एक्शंस इवन व्हाइल परफॉर्मिंग ऑल काइंड्स ऑफ एक्टिविटीज ತಾನಾಗೇ ಬಂದ ಲಾಭದಿಂದ ತೃಪ್ತನಾಗಿ ಮತ್ತು ಅಸೂಯೆಯಿಂದ ಮುಕ್ತನಾಗಿ ಅವರು ಜೀವನದ ದ್ವಂದ್ವಗಳನ್ನು ಮೀರಿದ್ದಾರೆ ಯಶಸ್ಸು ಮತ್ತು ವೈಫಲ್ಯದಲ್ಲಿ ಸಮಚಿತ್ತರಾಗಿ ಎಲ್ಲ ರೀತಿಯ ಚಟುವಟಿಕೆಗಳನ್ನು ನಿರ್ವಹಿಸುವಾಗಲೂ ಅವರು ತಮ್ಮ ಕರ್ಮಕ್ಕೆ ಬಂಧಿಯಾಗಿರುವುದಿಲ್ಲ गत गतगत सङ्गस्य सङ्गस्य मुक्तस्य मुक्तस्य ज्ञान ज्ञान अवस्थित अवस्थित चेतसः चेतसः यज्ञाय यज्ञाय आचरतः आचरतः कर्म कर्म समग्रम् समग्रं प्रविलीयते प्रविलीयते गतसङ्गस्य मुक्तस्य गतसङ्गस्य ज्ञानावस्थितचेतसः ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म यज्ञायाचरतः कर्म समग्रम् प्रविलीयते समग्रं प्रविलीयते गतसङ्गस्य मुक्तस्य ज्ञानावस्थित चेतसः गतसङ्गस्य मुक्तस्य ज्ञानावस्थित यज्ञायाचरतः कर्म समग्रं प्रविलीयते यज्ञायाचरतः कर्म समग्रं प्रविलीयते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते गतसंगस्य मुक्तस्य ज्ञानावस्थित चेतसः यज्ञायाचरत कर्म समग्रं प्रविलीयते They are released from the bondage of material attachments and their intellect is established in divine knowledge. ಸಿನ್ಸ್ಫಾರ ಬಂಧನದಿಂದ ಬಿಡುಗಡೆ ಹೊಂದುತ್ತಾರೆ ಮತ್ತು ಅವರ ಬುದ್ಧಿಯು ದೈವಿಕ ಜ್ಞಾನದಲ್ಲಿ ಸ್ಥಾಪನೆ ಆಗುತ್ತದೆ ಅವರು ಎಲ್ಲ ಕ್ರಿಯೆಗಳನ್ನು ಯಜ್ಞವಾಗಿ ಅಂದರೆ ಎಲ್ಲರಲ್ಲೂ ಇರುವ ಭಗವಂತನಿಗೆ ಅರ್ಪಣೆ ಎಂಬ ಮನೋಭಾವದಿಂದ ಮಾಡುವುದರಿಂದ ಅವರು ಎಲ್ಲಾ ಕರ್ಮ ಪ್ರತಿಕ್ರಿಯೆಗಳಿಂದ ಮುಕ್ತರಾಗುತ್ತಾರೆ ಹವಿಹಿ ಹವಿಹಿ ಬ್ರಹ್ಮ हुतं हुतं एव तेन तेन गन्तव्यं गन्तव्यं ब्रह्म ब्रह्म समाधिना समाधिना ब्रह्मार्पणं ब्रह्म हविर् ब्रह्मार्पणं ब्रह्म हविर् ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मैव तेन गन्तव्यम्

ब्रह्मैव तेन गन्तव्यम् ब्रह्म कर्म समाधिना ब्रह्मैव तेन गन्तव्यम् ब्रह्म समाधिना ब्रह्मार्पणम् ब्रह्म हविर्ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्म कर्म समाधिना ब्रह्मार्पणम् ब्रह्म हविर्ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्म कर्म समाधिना पुर्दुस् who are completely absorbed in god consciousness. the oblation is brahman. the ladle with which it is offered is brahman. the act of offering is brahman and the sacrificial fire is also brahman. such persons who view everything as god easily attain him. Ishvara naivedyavu brahma. Adhano, ಅರ್ಪಿಸುವ ಸಾಧನ ಬ್ರಹ್ಮ ನೈವೇದ್ಯದ ಅರ್ಪಣೆಯ ಕ್ರಿಯೆಯು ಬ್ರಹ್ಮ ಮತ್ತು ಯಜ್ಞದ ಅಗ್ನಿಯೂ ಬ್ರಹ್ಮವೇ ಎಲ್ಲವನ್ನೂ ಭಗವಂತನೇ ಎಂದು ನೋಡುವ ಅಂತಹ ವ್ಯಕ್ತಿಗಳು ಭಗವಂತನನ್ನೇ ಸುಲಭವಾಗಿ ಪಡೆಯುತ್ತಾರೆ